ॐ श्रीगणेशाय नमः। नारायणस्तुतिः। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथं। यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुवन्ति दिव्यस्तवैः वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततदगतेन मनसा पश्यन्ति यं योगिनाम् यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविन्द गरुडध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुण्ठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ राम तपोवनादिगमनं हृत्वा मृगान् काञ्चनं वैदेही हरणं जटायुमरणं सुग्रीव सम्भाषणं बाले निर्दलनं समुद्रतरणं लङ्कापुरी दाहनं पश्चाद् रावण कुम्भकर्ण हननम् एतद्विरामायणम्। आदौ देवकी गर्भजननं गोपीगृहे वर्धनं मायापूतन जीवितापहरणं गोवर्धनोद्धारणं कंसोच्छेदन कौरवादिहननं कुन्तीसुता पालनम्। एतत् श्रीमद्भागवत पुराण कथितं श्रीकृष्ण लीलामृतं कस्तूरीतिलकं ललाटपटले वक्षस्थले कौस्तुभम् नासाग्रे मरवोक्तिकङ्करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनं सुललितं कण्ठे च मुक्तावलिः गोपालस्त्री परिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिमिन्दुवदनं बर्हावतन् सप्रियम् श्रीवत्साङ्कमदार कौस्तुभधरं पीताम्बरं सुन्दरं गोपीनां नयनोत्पलार्चिततनुं गोपसङ्घावृतम् गोविन्दं कलवेणुनादनपरं दिव्याङ्गभूषं भजे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलकौस्तुभं श्रियम् नमामि विष्णो शिरसा चतुर्भुजम् त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणं त्वमेव सर्वं मम देव राम रामेति रमे रामे मनोरमे
सहस्रनाम तत्तुल्यं राम नाम वरानने नारायण स्तुतिः यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभु विष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभ विष्णवे वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवं पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकं दैवतं लोके किं व्याप्येकं परायणं स्तुवन्तः कं कमर्चन्तः प्राप्नुयार्मानवा शुभम् को धर्मः सर्वधर्माणां भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्म संसार बन्धनात् भीष्म उवाच जगत्प्रभुं देवदेवम् अनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः शततोत्थितः तमेव चार्चयन् नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यश्च यजमानश्च मेव च अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन्नित्यं सर्वदुःखादिको भवेत् ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम् एष मे सर्वधर्माणां धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षास्तुवच्चै नरः सदा परमं यो महत्तेजः परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणं पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलं दैवतं दैवतानां च भूतानाभ्यो यः पिता यथा सर्वाणि भूतानि भवत्यादियुगागमे यस्मिश्च प्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोर्नाम सहस्रं मे शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम सहस्रं मे वेदव्यासो महामुनि छन्दोनुष्टुप् तथा देवी भगवान् देवकी सुतः अमृतासूद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामहृदयं तस्य शान्त्यर्थं विनियोजयेत् विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेक रूप दैत्यान्तं नमामि पुरुषोत्तमम् ओम अस्य श्री विष्णुर्दिव्य सहस्रनाम स्तोत्र मंत्रस्य श्री वेदव्यास भगवान ऋषिः अनुष्टुप् छन्दः श्री महाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतासूद्भवो भानुरिति बीजं देवकी नन्दनः तृष्टेति शक्तिः उद्भवः क्षोभणो देवः इति परमो मन्त्रः शृंख भिन्नन्दकी चक्री कीलकं सारंग धन्वा गदाधरः इत्यास्त्रम् रथांगपाणिरक्षोभ्य इति नेत्रम् त्रिसामा सामगः सामेति कवचम् आनन्द परब्रह्मेति योनिः ऋतुः सुदर्शनः कालः इति दिग्बन्धनः श्री विश्वस्वरूप इति ध्यानम् श्री महाविष्णुपीत्यर्थे सहस्रनाम स्तोत्र पाठे विनियोगः ओम विश्वं विष्णुर्वषट्कारो भूत भव्य भवत् प्रभुः भूतकृत् भूतभृद्भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वाशिवस्ताणुर्भूतादिनिधिरव्ययः सम्भवो भावनो भरता प्रभवः प्रभुरीश्वरः
स्वयंभू शम्भुरादित्यः पुष्कराक्षो महास्वनाः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनस्तष्टा स्तविष्टा स्थिरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रपूतस्त्रीककुब्धामं पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठा श्रेष्ठा प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमः अनुत्तमो धुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेता प्रजाभवः आ संवत्सरो व्याला प्रत्ययः सर्वदर्शनः अजा सर्वेश्वरः सिद्धा सिद्धि सर्वाधिरच्युतः वृषा कपिमेयात्मा सर्वयोगिविनिश्रितः वसुर्वसुमना सत्या समात्मा समितः समः अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगा सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदभ्याङ्गो वेदाङ्गो वेदवित् कविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षा कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दृष्टिचतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्गददादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसु उपेन्द्रः उपेन्द्रो वामनः प्रांशुरमोघः सुचिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेदो वेद्या सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यो वपु श्रीमान् मे आत्मा महाधृत् महेशवासो वही भर्ता श्रीनिवासः सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविन्दाम्पतिः मरीचिर्दमनो हंसा सुवर्णो भुजगोत्तमः हिरण्यनाभा सुतपः पद्मनाभा प्रजापतिः अमृत्यो सर्वदिक्सिंहा सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणा शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धामा सत्या सत्यपराक्रमः निमिषो निमिषस्तग्भिर्वाचस्पतिरुदारधिः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृता संप्रदर्दनः आसंवर्तको वह्निरनिलो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वदृग्विश्वविभुः सत्कर्ता सत्कृता साधुर्जयनुर्नारायणो नरः असंख्येयो प्रमेयात्मा सृष्टा सृष्टिकिच्छुचिः सिद्धार्था सिद्धसंकल्पा सिद्धिदा सिद्धसाधनः वृषा हि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा शिवविष्टा प्रकाशनः ओजस्तेजो दिधिरः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतासूद्भवो भानु शशबिन्दु सुरेश्वरः औषधं जगता सेतो सत्यधर्म पराक्रमः भूतभव्यभवत्नाथा पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैकमायो महत्स्वनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टा श्रेष्ठेष्टा शिखण्डी नहुसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युता प्रतिता प्राणा प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमन्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो धूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः सौर्यजनेश्वरः अनुकूला सता वर्ता पद्मिः पद्मनिवेक्षणः पद्मनाभो रवीन्द्राक्षः पद्मगर्भः शरीरभृद् महर्षिवृद्धो वृत्तात्मा महोक्षो गरुडध्वजः
अतुलः संभवो भीमा समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरासः महीधरो महाभागो वेगवान् वितासनः उद्भवः क्षोभणो देवा श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुवः व्यवसाय व्यवस्थानास्थानास्तानदो ध्रुवः परर्दे परमः स्पष्टस्तुष्टा पुष्टा शुभेक्षणः रामो विरामो बिरजो मार्गो नेयो नयो नयः वीराशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुंठा पुरुष प्राण प्राणः प्रणः पृथु हिरण्यगर्भा शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतो सुदर्शनः काल परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावणस्ताणु प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्वाणास्तविष्टो भूधर्यूपो महामखः नक्षत्र नेमि नक्षत्रे क्षमा क्षमा शमीहनः यज्ञो महीजश्च क्रतु सत्रासतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृता सुमुखा सूक्ष्मा सुघोषा सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारुणः स्वापना सबसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्से रत्नगर्भाधनेश्वरः धर्मभुक् धर्मकित् धर्मी शतमक्षरमक्षरम् अभिज्ञाता सहस्रासुरविधाता कृतलक्षणः गवस्तनेमि सत्त्वस्ता सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृग्गुरो उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमा पुरुजित पुरुषोत्तमः विनयो जयः सत्यसन्ध्यो दसारः सात्वतां पतिः जीवो विनतां साक्षी मुकुन्दो वितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महरः स्वाभाव्योजिता मित्र प्रमोदनः आनन्दो नन्दनो नन्दा सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृंगः कृतान्तकृत् महाबराहो गोविन्दा सुषेणा कनकाङ्गदी गुह्यो गभीरो गैनो गुप्तश्चक्रगदाधरः वेद्या साङ्गोचितः कृष्णो दृढा सङ्कर्षणोच्युतः वारुणो वरुणो वृक्षा पुष्कराक्षो महामना भगवान् भगः नन्दी वनमाली हरायुधा आदित्यो ज्योतिरादित्या सहिष्णुर्गति सत्तमः शुदन् वाखण्ड परशुर्दारुणो द्रविणप्रदः द्विस्पृक् सर्वदिग्व्यासो वाचस्पतिरयो निजः त्रिसामः सामः निर्वाणं भेषजं विसग संन्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणः शुभाङ्गः शान्तिदात्वष्टा कुमुदा कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ते निवृतात्मा संक्षिप्ता चेमकृच्छिवः श्रीवत्स वक्षा श्रीवासा श्रीपते श्रीमताम्बरः श्रीदा श्रीसा श्रीनिवासा श्रीनिधि श्रीविभावनः श्रीधरा श्रीकरा श्रेया श्रीमालोकत्रयाश्रयः स्वक्षा शङ्खसतानन्दो नन्दिर्ज्योतिगणेश्वरः वीतात्मा विधेयात्मा सत्कीर्तिर्चिह्न संशयः उदीर्णा सर्वतश्चक्षुरनीशा शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिसमानर्चितः कुम्भो विशुद्धात्मा विशोद्धनः अनिरुद्धो प्रतीर्ता प्रद्युम्नो वितविक्रमः कालनेमिनिः वीरा सौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरे कामदेवा कामपाला कामेकान्ता कृतागमः अनिर्देश्यो पुरुविष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनम् ब्रह्मविद् ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महावीः स्तभ्यः स्तवप्रियः
स्तोत्रम स्तुति स्तोत्रावरण प्रियः पूर्णा पूरयिता पुण्या पूर्णकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो युधश्रेष्ठा सन्निवासा सुयामुनः भूता वासो वासुदेवा सर्वासु निलयो नलः दर्पः दर्पतो दीप्तो दुर्धरोत्तापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिवान् अनेकमूर्तिरव्यक्ता सतमूर्ति सताननः एको नैका सवाका किं यत्तत्पद्मनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदिः वीरः विषमा सूर्यो धृताशीलश्चलाचलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृग् सुमेधा मेजुदो धन्या सत्यवेदाधराधरः तेजो वृक्षो दिद्वरः सर्वशस्त्रवृताम्बरः उपग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्भावश्चतुर्व्यूहश्चतुर्गति चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृतात्मा दुर्जन्यो दुतविक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः सुभाङ्गो लोकसाराङ्गा सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उदवः सुन्दरः सुन्दो रत्नाभासुलोचनः अर्को वाजसनः शृङ्गी जयन्ता सरविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागेश्वरेश्वरः महार्तो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यो पावनो निलः अमृतासोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुवृता सिद्धा शत्रुदिच्छत्रुतापनः न्यग्रोधो धुन्धरो स्वत्थश्चाणुरान्ध्रनिषूदनः सहस्रार्थे सप्तजीवा सप्तादौ सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृतस्थूलो गुणभृन्निर्गुणो महान् आदृता सधृता साक्षात् प्रागवंशो वंशवर्धनः भारभीत्कत्तो योगी योगी सा सर्वकामदः आश्रमाश्रमणा सामा सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितां दमः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्या सत्यधर्मपरायणः अभिप्राया प्रियारोह प्रकृत्प्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचिर्हुत विभो रविर्विलोचनः सूर्यो सवितार विलोचनः अनन्तो हुत भुग्भोग्धा सुखदो नैग्रजो ग्रजः अनिर्वाणा सदा मर्षि लोकाधिष्ठानमद्भुतः सनातमः कपिरः कपिरव्ययः स्वस्तिदा स्वस्तिकिः स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अराद्रा कुण्डली चक्रे विक्रमर्जुत्शासनः शब्दातिका शब्दसः सुशीरः सर्वरीकरः अक्रूरापेशलो दक्षो दक्षिणा दक्षिणाम्बरः विद्वत्तमो वेतभयः पुण्यः श्रवण कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपादन्तस्य जितमन्युर्भयापः चतुरस्तो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जन्नो जन्मनादिभिर्भीमो भीम पराक्रमः आधार निलयो धाता पुष्पः स प्रजागरः ऊर्ध्वङ्गः सदपदाचारः प्राणदः प्रणः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजराधिगः भूर्भुवः स्वतरस्तारा सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद् यज्ञकृद् यज्ञे यज्ञभुग् यज्ञसाधनः यज्ञान्तकृत् यज्ञगुह्यामन्मन्नाद एव च आत्मयोनि स्वयं जातो वैखानः श्यामगायनः देवकी नन्दनः तष्टाचिते सह पापनाश शङ्खभृन्नन्दकी चक्रे सारंग धन्वा गदाधरः रथांग पाणिरक्षोभ्यः सर्वप्रहरणायुधः ओम नमः इति
वनमाले वनमाले गदीसाङ्गे शङ्खे चक्रे च नन्दिके श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतु। भीष्म उवाच इदीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम्। य इदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः। वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धा स्यात् शूद्रो सुखमवाप्नुयात्। धर्मार्थे प्राप्नुयात् धर्मामर्थार्थे चार्थमाप्नुयात्। कामान् प्राप्नुयात् कामे प्रजार्थे प्राप्नुयात् प्रजान्। भक्तिमानाय सदोत्थाय सुरुचिर्गतिमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत्। यसा प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रेयवाप्नोति श्रेयः प्राप्नोति नोत्तमम्। न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति। भवत्यरोगो दुतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तो मुच्येतापत्रापदः। दुर्गानेत्रस्तासु पुरुषा पुरुषोत्तमम् स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः। वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनम्। न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते। इमं स्तुवन् मदीयाना सद्दा भक्ति समन्वितः युज्येतात्मसुखं शान्ति श्रीधृति कीर्ति स्मृतिभिः। न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः। भवन्ते कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौश्चन्द्रार्क नक्षत्राणां खं दिशो भूर्महो ददे। वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुर गन्धर्वा क्षयरोक्षरमक्षरम्। जगद्वशे वर्तेदं कृष्णस्य चराचरम्। इन्द्रियाणि मनो बुद्धि सत्त्वं तेजो बलं धृति। वासुदेवात्मकान्याहु क्षेत्रं क्षेत्रज्ञ एव च। सर्वागमनामाचारा प्रथमं परिकल्पते। आचार प्रभवो धर्मा धर्मस्य प्रभुरचितः। ऋषयः पितरो देवा महाभूतानि धातवः। जङ्गमान् जङ्गमं चेदं जगत् नारायणोद्भवम्। योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशस्त्राणि विज्ञानमेतत् सर्वं जनार्दनम्। एको विष्णुर्महद्भूतं पृथक् भूतान्यकेशवः। त्रिलोक्यान् व्याप्तभूतात्मा भुक्ते भुगुवयः। इमं स्तुवन् भगवतो विष्णुर्व्यासेन कीर्तितम्। परपठेद् यः इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रभुवाप्ययम्। भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्। ॐ श्रीगणेशाय नमः। नारायणस्तुतिः शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथम्। यं ब्रह्मा वरुणेन्द्र रुद्रमरुतः स्तुवन्ति दिव्यस्तवैः। वेदैः साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगाः। ध्यानावस्थिततदगतेन मनसा पश्यन्ति यं योगिनाम्। यस्यान्तं न विदुः सुरासुरगणाः देवाय तस्मै नमः। हे राम पुरुषोत्तम नरहरे नारायण केशव गोविंद गरुड़ध्वज गुणनिधे दामोदर माधव। हे कृष्ण कमलापते यदुपते सीतापते श्रीपते वैकुंठाधिपते चराचरपते लक्ष्मीपते पाहि माम्। आदौ राम तपोवनादिगमनं हृत्वा मृगां काञ्चनं वैदेही हरणं जटायुमरणं
सुग्रीव सम्भाषणम् बाले निर्दलनम् समुद्रतरणम् लङ्कापुरी दाहनम् पश्चाद् रावण कुम्भकर्ण हननम् एतद्विरामायणम् आदौ देवकी गर्भजननम् गोपी गृहे वर्धनम् मायापूतन जीवितापहरणम् गोवर्धनोद्धारणम् कंसोच्छेदन कौरवादि हननम् कुन्तीसुता पालनम् एतत् श्रीमद्भागवत पुराण कथितम् श्रीकृष्ण लीलामृतम् कस्तूरीतिलकम् ललाट पटले वक्षस्थले कौस्तुभम् नासाग्रे मरवोक्तिकङ्करतले वेणुः करे कङ्कणम् सर्वाङ्गे हरिचन्दनम् सुललितम् कण्ठे च मुक्तावलिः गोपालस्त्री परिवेष्टितो विजयते गोपालचूडामणिः फुल्लेन्दीवरकान्तिमिन्दुवदनम् बर्हावतन् सप्रियम् श्रीवत्साङ्कमदार कौस्तुभधरम् पीताम्बरम् सुन्दरम् गोपीनाम् नयनोत्पलार्चिततनुम् गोपसङ्घावृतम् गोविन्दम् कलवेणुनादन परम् दिव्याङ्गभूषम् भजे सशङ्ख चक्रम् सकिरीटकुण्डलम् सपीतवस्त्रम् सरसीरुहेक्षणम् सहारवक्षस्थलकौस्तुभम् श्रियम् नमामि विष्णो शिरसा चतुर्भुजम् त्वमेव माता च पिता त्वमेव बन्धुश्च सखा त्वमेव विद्या द्रविणम् त्वमेव सर्वम् मम देव राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यम् राम नाम वरानने नारायण स्तुतिः यस्य स्मरणमात्रेण जन्म संसार बन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभु विष्णवे नमः समस्तभूतानामादिभूताय भूभृते अनेक रूप रूपाय विष्णवे प्रभ विष्णवे वैशम्पायन उवाच श्रुत्वा धर्माण शेषेण पावनानि च सर्वशः युधिष्ठिरः शान्तनवम् पुनरेवाभ्यभाषत युधिष्ठिर उवाच किमेकम् दैवतम् लोके किं व्याप्येकम् परायणम् स्तुवन्तः कमर्चन्तः प्राप्नुयार्मानवा शुभम् को धर्मः सर्वधर्माणाम् भवतः परमो मतः किं जपनमुच्यते जन्तुर्जन्म संसार बन्धनात् भीष्म उवाच जगत्प्रभुम् देवदेवम् अनन्तम् पुरुषोत्तमम् स्तुवन्नाम सहस्रेण पुरुषा शततोत्थितः तमेव चार्चयन् नित्यम् भक्त्याः पुरुषमव्ययम् ध्यायन् स्तुवन्नमस्यश्च यजमानश्च मेव च अनादिनिधनम् विष्णुम् सर्वलोकमहेश्वरम् लोकाध्यक्षम् स्तुवन् नित्यम् सर्वदुःखादिको भवेत् ब्रह्मण्यम् सर्वधर्मज्ञम् लोकानाम् कीर्तिवर्धनम् लोकनाथम् महद्भूतम् सर्वभूतभवोद्भवम् एष मे सर्वधर्माणाम् धर्मोऽधिकतमो मतः यद्भक्त्या पुण्डरीकाक्षास्तुविच्चै नरः सदा परमं यो महत्तेजा परमं यो महत्तपः परमं यो महद्ब्रह्मा परमं यः परायणम् पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं दैवतानां च भूतानाभ्यो यः पिता यथा सर्वाणि भूतानि भवत्यादियुगागमे यस्मिश्चाप्रलयं यान्ति पुनरेव युगक्षये तस्य लोकप्रधानस्य जगन्नाथस्य भूपते
विष्णोर्नाम सहस्रम मैं शृणु पापभयापहम् यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये ऋषिर्नाम सहस्रम मैं वेदव्यासो महामुनि छन्दोनुष्टुप् तथा देवी भगवान् देवकी सुतः अमृतासूद्भवो बीजं शक्तिर्देवकी नन्दनः त्रिसामहृदयं तस्य शान्त्यर्थं विनियोजयेत् विष्णुं जिष्णुं महाविष्णुं प्रभविष्णुं महेश्वरम् अनेक रूप दैत्यान्तं नमामि पुरुषोत्तमम् ओम अस्य श्री विष्णुर्दिव्य सहस्रनाम स्तोत्र मंत्रस्य श्री वेदव्यास भगवान ऋषिः अनुष्टुप् छन्दः श्री महाविष्णु परमात्मा श्रीमन्नारायणो देवता अमृतासूद्भवो भानुरिति बीजं देवकी नन्दनः तृष्टेति शक्तिः उद्भवः क्षोभणो देवः इति परमो मंत्रः शृंखभिन्नन्दकी चक्री कीलकम् सारंग धन्वा गदाधरः इत्यास्त्रम् रथांगपाणिरक्षोभ्य इति नेत्रम् त्रिसामा सामगः सामेति कवचम् आनंद परब्रह्मेति योनिः ऋतुः सुदर्शनः कालः इति दिग्बन्धनः श्री विश्वस्वरूप इति ध्यानम् श्री महाविष्णुपीत्यर्थे सहस्रनाम स्तोत्र पाठे विनियोगः ओम विश्वं विष्णुर्वषट्कारो भूत भव्य भवत् प्रभुः भूतकृत् भूत वृद्भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधान पुरुषेश्वरः नारसी वपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्ताणुर्भूतादिनिधिरव्ययः सम्भवो भावनो भरता प्रभवः प्रभुरीश्वरः स्वयंभू शंभुरादित्यः पुष्कराक्षो महास्वनाः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो ऋषिकेशः पद्मनाभो मरप्रभुः विश्वकर्मा मनस्तष्टा स्तविष्टा स्थिरो ध्रुवः अग्राह्य शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रपूतस्त्रेककुब्धामं पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमाक्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्मा विश्वरेता प्रजाभवः संवत्सरो व्याला प्रत्ययः सर्वदर्शनः अजा सर्वेश्वरः सिद्धा सिद्धि सर्वाधिरच्युतः वृषा कपिमेयात्मा सर्वयोगि विनिश्रितः वसुर्वसुमना सत्य समात्मा समितः समः अमोघा पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिस्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपः सर्वगा सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदभ्यांगो वेदांगो वेदवित्कविः लोकाध्यक्षासुराध्यक्षो धर्माध्यक्षा कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दृष्टिचतुर्भुजः प्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्गददाधिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसु उपेन्द्रः उपेन्द्रो वामनः प्रांशुरमोघः सुशिरुर्जितः अतीन्द्रः संग्रहः सर्गो धृतात्मा नियमो यमः वेदो वेद्या सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश
महेश्योपु श्रीमान मे आत्मा महाधृत महेशु वासो वही भरता श्रीनिवास सतां गतिः अनिरुद्धासुरानन्दो गोविन्दो गोविन्दां पतिः मरीचिर्दमनो हंसा सुवर्णो भुजगोत्तमः हिरण्यनाभा सुतपः पद्मनाभा प्रजापतिः अमृत्यो सर्वदिक्सिंहा सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणा शास्ता विश्रुतात्मा सुरारिः गुरुर्गुरुत्तमो धामा सत्या सत्य पराक्रमः निमिषो निमिषस्तग्भिर्वाचस्पतिरुदारधिः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृतात्मा संवृता संप्रदर्दनः आसंवर्तको वह्निरनिलो धरणीधरः सुप्रसादा प्रसन्नात्मा विश्वदृग्विश्वविभुः सत्कर्ता सत्कृता साधुर्जयनुर्नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्टा सृष्टिकिच्छुचिः सिद्धार्था सिद्ध संकल्पा सिद्धिदा सिद्ध साधनः वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्ता श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपा शिवविष्टा प्रकाशनः ओजस्तेजो दिधिरः प्रकाशात्मा प्रतापनः वृद्धः स्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्धुतिः अमृतासूद्भवो भानु सस्बिन्दु सुरेश्वरः औषधं जगता सेतो सत्यधर्म पराक्रमः भूतभव्यभवत्नाथा पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृतयुगावर्तो नैकमायो महत्स्वनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टा सृष्टिष्टा शिखण्डी नहुसो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युता प्रतिता प्राणा प्राणदो वासवानुजः अपां निधिरधिष्ठानमप्रमन्तः प्रतिष्ठितः स्कन्दः स्कन्दधरो दूर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरा सौर्यजनेश्वरः अनुकूला सता वर्ता पद्मिः पद्मनिवेक्षणः पद्मनाभो रवीन्द्राक्षः पद्मगर्भः शरीरभृद् मार्षवृद्धो वृत्तात्मा महोक्षो गरुडध्वजः अतुलः संभवो भीमा समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् वितासनः उद्भवः शोभनो देवा श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुवः व्यवसाय व्यवस्थाना संस्थानास्तानदो ध्रुवः परर्दे परमः स्पष्टस्तुष्टा पुष्टा सुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीराशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुंठा पुरुष प्राण प्राणः प्रणः पृथु हिरण्यगर्भा शत्रुघ्नो व्याप्तो वायुरथोक्षजः ऋतो सुदर्शनः काला परमेष्टि परिग्रह उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावणस्ताणु प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशो महाभोगो महाधनः अनिर्वाणास्तविष्टो भूर्धर्यूपो महामखः नक्षत्र नेमि नक्षत्री क्षमा क्षमा शमीहनः यज्ञो महीजश्च क्रतु सत्रासतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुवृता सुमुखा सूक्ष्मा सुघोषा सुखदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारुणः स्वापना सबसो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सी रत्नगर्भाधनेश्वरः धर्मभुक् धर्मकिद्धर्मी शतमक्षरमक्षरम् अभिज्ञाता सहस्रासुरविधाता कृतलक्षणः गवस्तनेमि सत्त्वस्ता सिंहो भूतमहेश्वरः आतिदेवो महादेवो देवेशो देवभृग्गुरो उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपो मृतपः सोमा
पुरुजित पुरुषोत्तमः विनयो जयः सत्यसन्ध्यो दसारः सात्वतां पतिः जीवो विनतां साक्षी मुकुन्दो वितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महरः स्वाभाभ्योजिता मित्रा प्रमोदनः आनन्दो नन्दनो नन्दा सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृत् महाबराहो गोविन्दा सुषेणा कनकाङ्गदी गुह्यो गभीरो गैनो गुप्तश्चक्रगदाधरः वेद्या साङ्गोचितः कृष्णो दृढा सङ्कर्षणोच्युतः वारुणो वरुणो वृक्षा पुष्कराक्षो महामना भगवान् भगः नन्दी वनमाली हरायुधा आदित्यो ज्योतिरादित्या सहिष्णुर्गतिसत्तमः सुधन्वाखण्ड परशुर्दारुणो द्रविणप्रदः द्विस्पृक् सर्वदिग्व्यासो वाचस्पतिरयो निजः त्रिसामगः सामः निर्वाणम्भे सुजम्बिषग् सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणः शुभाङ्गः शान्तिदा त्वष्टा कुमुदा कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ते निवृतात्मा संक्षिप्ता चेमकृच्छिवः श्रीवत्सवक्षा श्रीवासा श्रीपते श्रीमताम्बरः श्रीदा श्रीसा श्रीनिवासा श्रीनिधि श्रीविभावनः श्रीधरा श्रीकरा श्रेया श्रीमालोकत्रयाश्रयः स्वक्षा शङ्खसतानन्दो नन्दिर्ज्योतिगणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिर्चिह्न संशयः उदीर्णा सर्वतश्चक्षुरनीशा शाश्वतस्थिरः भूतयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिसमानर्चितः कुम्भो विशुद्धात्मा विशोद्धनः अनिरुद्धो प्रतिर्ता प्रद्युम्नो वितविक्रमः कालनेमिनिः वीरासौरिः सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवा केशिहा हरे कामदेवा कामपाला कामेकान्ता कृतागमः अनिर्देश्य पुर्विष्णुर्वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनम् ब्रह्मविद् ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मण प्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाकर्तुर्महायज्वा महायज्ञो महावीः स्तभ्यः स्तवप्रियः स्तोत्रम् स्तुति स्तोत्रावरण प्रियः पूर्णा पूरयिता पूर्ण्या पूर्णकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गति सत्कृति सत्ता सद्भूति सत्परायणः शूरसेनो युधश्रेष्ठा सन्निवासा सुयामुनः भूता वासो वासुदेवा सर्वासु निलयो नलः दर्पः दर्पतो दीप्तो दुर्धरोत्तापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिवान् अनेकमूर्तिरव्यक्ता सतमूर्ति सताननः एको नैकासवाकः किं यत्तत्पद्मनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमा सूर्यो धृताशीलश्चलाचलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकदृग् सुमेधा मेजुदो धन्या सत्यवेदाधराधरः तेजो वृक्षो दिद्वरः सर्वशस्त्रवृताम्बरः वग्रहो निग्रहो व्याघ्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिर्चतुर्भावश्चतुर्व्यूहश्चतुर्गति चतुरात्मा चतुर्भावश्चतुर्वेद विदेकपात् समावर्तो निवृतात्मा दुर्जन्यो दुतविक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरार्यः शुभाङ्गो लोकसाराङ्गा सुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उदवा सुन्दरा सुन्दो रत्नाभा सुलोचनः अर्को वाजसनः शृङ्गी जयन्ता सरविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागेश्वरेश्वरः महार्तो महागर्तो महाभूतो महानिधिः कुमुदा कुन्दरः कुन्दा पर्जन्यो पावनो निरः अमृतासोऽमृत वपुः सर्वज्ञः सर्वतोमुखः सुलभा सुवृता सिद्धा शत्रुदिच्छत्रुतापनः न्यग्रोधो धुन्धरो स्वत्थश्चाणुरान्ध्रनिषूदनः सहस्रार्थे सप्तजीवा सप्तादौ सप्तवाहनः अमूर्तिरनघो चिन्त्यो भयकृद्भयनाशनः अणुर्बृहत्कृतस्थूलो गुणभृन्निर्गुणो महान् अधृता सधृता साक्षात् प्रागवंशो
वंशवर्धनः भारवेत्कत्तो योगी योगी सा सर्वकामदः आश्रमाश्रमणा सामा सुवर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितां दमः अपराजिता सर्वसहो नियन्ता नियमो यमः सत्त्वान् सात्विकः सत्या सत्यधर्मपरायणः अभिप्राया प्रियारोह प्रकृत्येति वर्धनः विहाय सगतिर्ज्योति सुरुचिर्हुत विभो रविर्विलोचनः सूर्यो सवितार विलोचनः अनन्तो हुत भुग्भोग्धा सुखदो नैकृजो गजः अनिर्वाणा सदा मर्षि लोकाधिष्ठानमद्भुतः सनातमः कपिरः कपिरव्ययः स्वस्तिदः स्वस्तिकिः स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः आराद्रा कुण्डली चक्रे विक्रमर्जुत्सासनः शब्दातिका शब्दसः सुशीरः सर्वरीकरः अक्रूरापे सलो दक्षो दक्षिणा दक्षिणाम्बरः विद्वत्तमो वेतभयः पुण्यः श्रवण कीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपादन्तस्य चितमन्युर्भयापः चतुरस्तो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः जन्नो जन्मनादिभिर्भीमो भीम पराक्रमः आधार निलयो धाता पुष्पः स प्रजागरः ऊर्ध्वङ्गः सदपदाचारः प्राणदः प्रणः प्रणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरादिगः भूर्भुवः स्वतरस्तारा सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृद् यज्ञकृद् यज्ञे यज्ञभुग् यज्ञसाधनः यज्ञान्तकृति यज्ञगुह्यामन्मन्नाद एव च आत्मयोनि स्वयं जातो वैखानः श्यामगायनः देवकी नन्दनः तष्टाचिते सह पापनाश शङ्खवृन्नन्दगी चक्रे सारंग धन्वा गदाधरः रथांग पाणिरक्षोभ्यः सर्वप्रहरणायुधः ॐ नमः इति वनमाले गदी सांगे शंखे चक्रे च नंदिके श्रीमान नारायणो विष्णुर्वासुदेवोऽभिरक्षतु भीष्म उवाच इदं कीर्तनीयस्य केशवस्य महात्मनः नाम्ना सहस्रं दिव्यानाम् अशेषेण प्रकीर्तितम् यैदं शृणुया नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सौमुत्रेह च मानवः वेदान्तको ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धन समृद्धा स्यात् शूद्रो सुखमवाप्नुयात् धर्मार्थे प्राप्नुयात् धर्मामर्थार्थे चार्थमाप्नुयात् कामान् प्राप्नुयात् कामे प्रजार्थे प्राप्नुयात् प्रजान् भक्तिमानाय सदोत्थाय सुरुचिर्गतिमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यथा प्राप्नोति विपुलं ज्ञाति प्राधान्यमेव च अचलां श्रेयवाप्नोति श्रेयः प्राप्नोति नोत्तमम् न वयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगो दुतिमान् बलरूप गुणान्वितः रोगातो मुच्यते रोगात् बद्धो मुच्येत बन्धनात् भयान् मुच्येत भीतस्तो मुच्येतापत्रापदः दुर्गाणि त्रस्तासु पुरुषा पुरुषोत्तमम् स्त्वन्नाम सहस्रेण नित्यं भक्ति समन्वितः वासुदेवाश्रयो मर्त्यो वासुदेव परायणः सर्वपाप विशुद्धात्मा याति ब्रह्म सनातनम् न वासुदेव भक्तानाम् अशुभं विद्यते क्वचित् जन्म मृत्युजरा व्याधि भयं नैवोपजायते इमं स्तुवन्मधीयाना सद्दा भक्ति समन्वितः युज्येतात्मसुखं शान्ति श्रीधृति कीर्ति स्मृतिभिः न क्रोधो न च मात्सर्यं न लोभो न शुभामतिः भवन्ते कृतपुण्यानां भक्तानां पुरुषोत्तमे द्यौश्चन्द्रार्क नक्षत्राणां खं दिशो भूर्महो ददे वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुर गन्धर्वा क्षयरोक्षरमक्षरम् जगद्वसे वर्तेदं कृष्णस्य चराचरम् इन्द्रियाणि मनो बुद्धि सत्त्वं तेजो बलं धृते वासुदेवात्मकान्याहु क्षेत्रं क्षेत्रज्ञ एव च सर्वागमनामाचारा प्रथमं परिकल्पते आचार प्रभवो धर्मस्य प्रभुरचितः ऋषयः पितरो देवा महाभूतानि धातवः जंगम
जङ्गमं चेदं जगन्नारायणोद्भवम् योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदा शस्त्राणि विज्ञानमेतत् सर्वं जनार्दनम् एको विष्णुर्महद्भूतं पृथक् भूतान्यकेशवः त्रिलोक्यां व्याप्तभूतात्मा भुक्ते भुगुवयः इमं स्तुवन् भगवतो विष्णुर्व्यासेन कीर्तितम् परपठेद् यः इच्छेत् पुरुषः श्रेयः प्राप्तुं सुखानि च विश्वेश्वरमजं देवं जगतः प्रभुवाप्ययम् भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवम्